वन्दे संस्कृतमातरं सर्वेभ्यः सुप्रभातं स्वस्ति श्रीप्लवनामसंवत्सरस्य पुष्यबहुलतृतीयाः शुक्रवासरस्य तदनु द्वाविंशत्युत्तरद्विसहस्रतमवर्षस्य जनवरी एकविंशतितमदिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् इयम् संस्कृतभारती तेलङ्गाणा सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका अनन्या कनिगल्पुला वार्तासम्पादकः सामलमोहनः अद्यतनवार्ताः आरोग्यवद्भ्यः जनेभ्यः करोना सूच्यौषधस्य बूस्टर् डोस् प्रदानस्य अत्यावश्यकता नास्ति केवलं व्याधिग्रस्तेभ्यः वृद्धेभ्यः न्यूनजनेभ्यः च एव प्रदातुं शक्यते इति च प्रपञ्चारोग्यसंस्थायाः प्रमुख वैज्ञानिका सौम्या स्वामिनाथन् महोदया ह्यः सूचिता भारतस्य प्रधानी श्रीमान् नरेन्द्रमोदीमहोदयः ह्यः मारिशस देशस्य सिविल् सर्विस् कलाशालायाः सौरव्यवस्थायाः च प्रारम्भम् अन्तर्जालमाध्यमेन कृतवान् आसीत् भारतस्य साहाय्येन स्वीयदेशे निर्मीयमानायाः मेट्रोपरियोजनायाः एकस्य मेट्रोस्थानकस्य नाम महात्मागान्धी स्थापयितुं मारिशस् प्रधानी श्रीमान् जुग्नाथ्महोदयः ह्यः निर्णयं स्वीकृतवान् आसीत् भारत डी आी ओ संस्था हड़डिशाबालासोर क्षिपणी प्रयोगकेंद्रा ब्रमो सूपर्सोसंकृतक्षिपणे प्रयोग सफला इति भारतस्य राजधान्यां देहल्यां हिमधूमिकायाः वर्धनेन भारतरेल्वे शाखा द्वाविंशति निरस्तीकृतवती आसीत् तथैव त्रयोदश रेल्यानानि विलम्बेन चलन्ति इति आन्ध्रप्रदेशे त्रिंशदधिकपञ्चशतोत्तरचतुस्सहस्र डिजिटल् ग्रन्थालयानां निर्माणम् आगामि जून् मासात् पूर्वं समापयेयुः एतेषु ग्रन्थालयेषु सङ्गणकानि उत्पीठिकाः आसन्दाः विद्युद्दीपाः व्यजनानि च यथाशीघ्रं स्थापनीयानि इति मुख्यमन्त्री श्रीमान् जगन्मोहनरेड्डिमहोदयः ह्यः अधिकारिणः सूचितवान् आसीत् तेलंगायां क्या अतिव्यास अद आरभ्यग्राषु ज्वरसर्वेक्षण कर्म ह्य निर्णय स्वीकृत तथा सर्व सर्वीय वैद्यालय करोना चिकित्सा ओषधा प्राणवायो भाणा संस्थाता इति च मन्त्री महोदयः ह्यः सूचितवान् आसीत् इति वार्ताः अद्यतनम् सुभाषितम् सन्धिविग्रहयानानि संस्थाप्यासनमेव च द्वैधीभावश्च विज्ञेयाः षड्गुणानीति वेदिनाम् भावः सन्धिः युद्धं यानं संस्थापनम् आसनं भेदभावः इत्यादयः राजनीतिकोविदानां षड्गुणाः भवन्ति महाराजः मन्त्रिणः च एतेषां प्रयोगं समुचितसमये कुर्युः इति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः जने जने रामायणचरितं प्रियजनभाषा संस्कृतम्